प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः राजस्थाने प्रथमं तावत् वंदे भारत एक्सप्रेस रेलयानं दृश्यश्रव्यतन्त्रमाध्यमेन समारप्स्यते। जयपुरतः दिल्ली कैंट रेल स्थात्रं यावत् सञ्चालयिष्यते वंदे भारत एक्सप्रेस रेलयानम्। भाजपा दलेन कर्णाटक विधानसभा निर्वाचनम् अवलम्ब्य 89,100 प्रत्याशी समन्विता प्रथमा सूची प्रकाशिता। अन्य वंचित वर्गाय 32 अनुसूचित जातेः कृते 30 अनुसूचित जनजातेः 16 अथ 8 महिलानां नामानि अत्र समाहितानि सन्ति। केन्द्रीय वित्तमन्त्रिणा भारतीय रिजर्व बैंकस्य अध्यक्षेण च G20 देशानां वित्तमन्त्रिणाम् उपवेशनस्य संयुक्तरूपेण सह अध्यक्षता करिष्यते। द्विदिनात्मकम् एतत् उपवेशनं वाशिंग्टन नगरे आयोज्यमानम् अस्ति। अत्र विभिन्नान्ताराष्ट्रिय क्षेत्र संघटनानां प्रायः 350 प्रतिनिधयः सहभागितां समाचरिष्यन्ति। विदेश मंत्री एस जयशंकरः युगांडा यात्रां समाप्य अद्य मोजाम्बिक देशं गमिष्यति। तत्र युगांडा देशे विदेशमन्त्री सौरोर्जा चालित जलापूर्ति परियोजनायाः शिलान्यास समारोहे सम्मिलितः अभूत्। भारतीय व्यापारिक समुदायेन समम् अपि मेलनं समाचरितम्। दिल्ल्याः न्यायालये अद्य मद्यकारी नीति प्रकरणे आपदलनेतुः मनीष सिसोदियायाः याचिका श्रवणं करिष्यति। सिसोदिया अधुना प्रवर्तन निदेशालयस्य निगडने अस्ति। अपि च IPL स्पर्धायाम् अद्य चेन्नई सुपर किंग्स दलस्य स्पर्धा राजस्थान रॉयल्स दलेन समं भविष्यति। गतदिने क्रीडिते द्वन्द्वे मुम्बई इंडियंस दलेन स्पर्धा मालिकायाः प्रथमः जयः प्राप्तः। रोमाञ्चकारी द्वन्द्वे दिल्ली कैपिटल्स दलं 6 स्तोभैः पराभूतमासीत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य दृश्य श्रव्य तन्त्रमाध्यमेन राजस्थानस्य प्रथमं वंदे भारत एक्सप्रेस रेलयानं हरितपताकां प्रदर्श्य प्रवर्तयिष्यति। रेलयानम् एतत् जयपुरात् दिल्ली कैंट रेल स्थात्रपर्यन्तं चलिष्यति। एतस्य नियमितसेवाः अप्रैल मासस्य आगामि 13 दिनाङ्कात् आरप्स्यन्ते। अत्र जयपुर अलवर गुरुग्रामेषु स्थात्रैः सार्धम् अजमेर दिल्ली कैंट स्थात्रे अपि भविष्यतः। नवीनं रेलयानं दिल्ली कैंट स्थात्रात् अजमेरं यावत् दौर्यं सपाद 5 होरात्मके काले प्राप्स्यति। एतदेव दौर्यम् इदानीं प्रवर्तमान सर्वोत्तम तीव्रगामी रेलयानं शताब्दी एक्सप्रेस इत्येतत् प्रायः सपाद 6 होरात्मके काले पूरयति। एवं प्रकारेण वंदे भारत रेलयानं प्रवर्तमान रेलयानस्य अपेक्षया 6 कलाः पूर्वमेव पूरयिष्यति। एतत् रेलयानं पुष्करम् अजमेर शरीफ दरगाहं समेत्य राजस्थानस्य प्रमुखानां पर्यटनस्थलानां सम्बन्धे अपि सुधारं करिष्यति। संवर्धितेन सम्बन्धेन क्षेत्रे सामाजिकार्थिक विकासोऽपि संवर्धिष्यते। राजस्थान्यां नवदिल्ल्यां द्विदिवसात्मकं मन्थनान्ते कर्णाटक निर्वाचनाय भाजपा दलेन 89,100 प्रत्याशिनां समन्विता प्रथमा सूचिः प्रकाशिता अस्ति। अस्यां सूच्याम् अन्य वंचित वर्गीय 32 अनुसूचित जातेः कृते 30 अनुसूचित जनजातेः 16 अथ 8 महिलानां नामानि समाहितानि सन्ति। अस्याः सूचेः वैशिष्ट्यमस्ति यत् 92 प्रत्याशिनः नवीनाः सन्ति, 5 प्रत्याशिनः अधिवक्तारः, 9 च चिकित्सकाः सन्ति। एतदतिरिच्य सेवानिवृत्तः IAS अधिकारी, एकः IPS अधिकारी, अन्येभ्यः च 3 अधिकारिभ्यः अवसरः प्रदत्तः अस्ति। कर्णाटक मुख्यमंत्री बसवराज बोम्मई शिवग्रामात् रणे अस्ति। तत्रैव राज्यस्य पूर्व मुख्यमन्त्रिणः वरिष्ठ भाजपा नेतुः BS येदियुरप्पा इत्येतस्य पुत्रः विजयेन्द्रः शिकारीपुरातः निर्वाचनरणे वर्तते। शिकारीपुरा येदियुरप्पा इत्येतस्य पारम्परिकासनम् अस्ति। एतद्वारं सः निर्वाचनरणे न वर्तते। 24,200 सदस्यीय कर्नाटक विधानसभायै मे मासस्य 10 दिनाङ्के मतदानं वर्तते। 13 च दिनाङ्के मतगणना सम्पत्स्यते। 89
इतनी सीटों की उन्होंने क्लियरेंस दी जिसकी आज हम घोषणा करने वाले हैं। सबसे बड़ी विशेषता अगर देखेंगे इस पूरी सूची में तो आपको दिखेगा कि पूरी सूची में जो हमारे फ्रेश कैंडिडेट नए लोगों को मौका देने वाली भारतीय जनता पार्टी है, उसमें से 52 लोग ऐसे हैं जिनको नए लोग हैं जिनको भारतीय जनता पार्टी ने उनको चुनाव के लिए चुना। रक्षामंत्री राजनाथ सिंह अद्य नवदिल्ल्यां रक्षा वित्तार्थशास्त्रेषु त्रिदिवसीयस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्घाटनं करिष्यति। सम्मेलने वैश्विक स्तरे सुरक्षा संबंधित समस्या समाह्वान संदर्भे नीति निर्मातृ शिक्षाविद प्राशासनिकाधिकारिभ्यः रक्षा वित्तार्थशास्त्रेषु स्वविचारानुभवान् प्रस्तोतुम् अवसरः लप्स्यते। सम्मेलने अमेरिका, ब्रिटेन, जापान, ऑस्ट्रेलिया, श्रीलंका, बांग्लादेश, केन्या देशानां प्रतिनिधयः प्रतिभागिनः भविष्यन्ति। सम्मेलनस्य उद्देश्यं विभिन्न प्रतिभागिनां मध्ये संवाद सहयोग संवर्धनम्, अधिकतम वित्तीय संसाधनानां रक्षा व्ययपत्रकस्य च प्रभावी कार्यान्वयनेन सार्धं देशस्य रक्षा सन्नद्धतायां योगदान प्रदानम् अस्ति। एतस्य सम्मेलनस्य लक्ष्यं विभिन्न देशानाम् उत्कृष्ट कार्यप्रणालीनाम् अनुभव विशेषज्ञतयोः प्रसारणम्, अन्ताराष्ट्रिय मानकानुरूपं भारतीय संदर्भे प्रक्रियाणां समन्वयनम् अस्ति। सम्मेलने विभिन्न विषयेषु चर्चाः स्युः इति। केन्द्रीय वित्तमंत्री पदासीना निर्मला सीतारमणवर्या अद्य भारतीय रिजर्व बैंकस्य अध्यक्षः शक्तिकांत दासः G20 देशानां वित्तमन्त्रिणाम् अथ केन्द्रीय बैंकाध्यक्षाणाम् उपवेशनस्य संयुक्तरूपेण सह अध्यक्षतां करिष्यतः। द्विदिनात्मकम् एतत् उपवेशनं वाशिंग्टन नगरे आयोज्यमानम् अस्ति। G20 सदस्य देशानां 13 आमन्त्रित देशानाम् अथ विभिन्नान्ताराष्ट्रिय क्षेत्र संघटनानां प्रायः 350 प्रतिनिधयः अत्र उपवेशने सहभागितां समाचरन्ति। अत्रान्तरे प्रतिनिधयः वैश्विक प्रकरणेषु व्यापक आयाम परिप्रेक्ष्ये बहुपक्षीय चर्चाः करिष्यन्ति। G20 FMCBG इत्युपवेशने 3 सत्राणि आयोजयिष्यन्ते। एतस्य उद्देश्यं खाद्योर्जा सुरक्षा समाधान वैश्विक ऋण शिथिलता प्रबंधनादि विषयेषु विचारं कृत्वा वित्तीय समावेशन प्रक्रियायाः समेधनम् अस्ति, येन अन्ताराष्ट्रिय करे अथ वित्तीय प्रगतौ वृद्धिः भवेत्। अत्रान्तरे भारतस्य G20 वित्त ट्रैक कार्ययोजनायाः अन्तर्गतं परिकल्पित परिणामेषु सञ्जाता प्रगतिः अपि समीक्षिष्यते। युगांडा यात्राकाले विदेशमन्त्री एस जयशंकरः अद्य जिंजा इत्यत्र राष्ट्रियापराध विज्ञान विश्वविद्यालयस्य एकस्य परिसरस्य उद्घाटनं करिष्यति। भारतस्य बहिः NFSU इत्यस्य प्रथम परिसरं स्थापनाय भारत युगांडा प्रशासनयोः मध्ये एकस्मिन् द्विपक्षीय सन्धिपत्रे ज्ञापनपरे हस्ताक्षराय अपि आशा अस्ति। अस्मात् प्राक् डॉक्टर जयशंकरः सौरोर्जया प्रचालित जलापूर्ति परियोजना शिलान्यास समारोहे भागं गृहीतवान् आसीत्। सः ट्वीट सन्देशेन उक्तं यत् इयं परियोजना 20 ग्रामीण जनपदेषु स्थितेभ्यः युगांडा देशस्य 5 लाख जनेभ्यः सुरक्षित जलापूर्तिं करिष्यति। दिल्ल्याः न्यायालयं मद्यकारी नीति प्रकरणे आपदलनेतुः मनीष सिसोदियाभिधस्य भूतपूर्वस्य उपमुख्यमन्त्रिणः याचिकाश्रवणं करिष्यति। सिसोदिया अधुना प्रवर्तन निदेशालयस्य निगडने अस्ति। एतस्मात् प्राक् प्रवर्तन निदेशालयः मार्च मासस्य 20 दिनाङ्के एतं दृश्यश्रव्यतन्त्रमाध्यमेन राउज एवेन्यू कोर्ट इत्येतस्मिन् न्यायालये प्रस्तुतः आसीत्। विशिष्टः न्यायाधीशः MK नागपालः मनीषस्य निगडनम् एतस्य अप्रैल मासस्य 3 दिनाङ्कं यावत् वर्धितवान् आसीत्। प्रधानमन्त्री नरेन्द्र मोदी श्वः अर्थात् बृहस्पतिवासरे दृश्यश्रव्यतन्त्रमाध्यमेन प्रायः 1,70,000 नवनियुक्तेभ्यः जनेभ्यः नियुक्तिपत्राणि प्रदास्यति। अत्रावसरे प्रधानमन्त्री नियुक्तिपत्र प्राप्तकर्तृणः सम्बोधयिष्यति। अवधेयं यत् अशेष देशतः चितानां जनानां नियुक्तिः भारत प्रशासनस्य अनेकेषु विभागेषु विभिन्न पदेषु करिष्यते।
अत्रान्तरे नवनियुक्तकर्मिणः कर्मयोगी प्रारम्भ इत्येतेन माध्यमेन स्वात्मना एव प्रशिक्षणस्य अवसरमपि प्राप्स्यन्ति। एतद् वृत्त्यवसरमेलकपरः उपक्रमः वृत्तिसर्जनाय प्रधानमन्त्रिणः प्रतिबद्धतां प्रदर्शयति। बाह्योत्तरवर्ती दिल्ली क्षेत्रे देशे निर्मितं हैंड ग्रेनेड इत्येतत् हस्तविस्फोटकं लब्धम्। आरक्षिभ्यः लब्धं सूचनानुसारं क्षेत्रात् प्रायः 10 विस्फोटकानि प्राप्तानि। एतस्मिन् प्रकरणे दिलीप नामकः एकः आरोपी अपि निगडितः। आरक्षिभ्यः मेट्रो विहारक्षेत्रेषु विस्फोटकप्राप्तेः सूचना लब्धा आसीत्। आरोपी प्रत्यक्षम् उक्तवान् यत् तस्य मित्रं काशीरामः उत सोनू तस्मै 10 विस्फोटकानि स्थापनाय दत्तवान् आसीत्। तेन समस्तानि विस्फोटकानि एकस्मिन् रासायनिके पुटके स्थापितानि, अथापि तत्पुटकं मेट्रो विहार क्षेत्रे एकस्मिन् निर्जनस्थाने गर्तं विधाय भूमौ स्थापितम् आसीत्। आरोपिणः दिलीपस्य चिह्नितलक्ष्येण वनविभागस्य भूमौ पुटकात् सर्वाणि विस्फोटकानि प्राप्तानि। दिल्ल्यारक्षिभिः विस्फोटकपदार्थाधिनियमस्य धारा 86/200 IPC इत्येतस्य अन्तर्गतम् एतत् प्रकरणम् अंकितम्। अधुना आरक्षिणः काशीरामम् उत सोनुं गवेषयन्ति, तस्य निगडनेन समस्तमपि वृत्तं ज्ञास्यते। म्यांमार देशस्य मध्यक्षेत्रे प्रायः 50 जनानां मृत्योः सूचना समागता। अवधेयं यत् सैन्यशासनस्य विरोधे आन्दोलनकारिभिः तत्र एकः कार्यक्रमः आयोजितः आसीत्। तं कार्यक्रमम् आलक्ष्य म्यांमार सेना आक्रमणं कृतवती, येन जनानां मृत्युः सञ्जाता। इतः पूर्वमपि गतमासस्य 14 दिनाङ्के म्यांमार सेना एकं बौद्धमठम् आलक्ष्य आक्रमणं कृतवती आसीत्, येन तत्रापि 28 जनानां मृत्युः सञ्जाता आसीत्। एषा सूचना विद्रोहि संघटनेन कारेन्नी नेशनलिस्ट डिफेन्स फोर्स इत्यनेन प्रकाशिता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी देशवासिनः मन की बात इत्येतस्य मासिक रेडियो कार्यक्रमस्य प्रश्नोत्तर्यां भागं ग्रहणाय आग्रहं कृतवान्। प्रधानमन्त्री स्वकीये एकस्मिन् ट्वीट सन्देशे उक्तवान् यत् प्रश्नोत्तर्याम् अधुनापि केचन दिवसाः सन्ति। यदि भवन्तः अधुना पर्यन्तम् अस्यां भागं न गृहीतवन्तः तर्हि अधुना अवश्यं प्रतिभागं कुर्वन्तु। कार्यक्रमस्य विगत 99 श्रृङ्खलाः पुनः शृणोतु, यत्र प्रेरक सामूहिक प्रयासाः रेखाङ्किताः सन्ति। भारतीयं रेल प्रशासनं ग्रीष्मकाले यात्रिणां सुविधायै 17,200 विशिष्टानि रेलयानानि चालयिष्यति। देशस्य प्रमुखस्थलानि रेलमार्गेण संयोक्तुं विशिष्ट रेलयानयोजना कृता अस्ति। रेलमन्त्रालयः उक्तवान् यत् एतत्काले एतानि विशिष्ट रेलयानानि 10,400 चक्राणि पूरयिष्यन्ति। देशस्य च प्रमुखगन्तव्यैः सह गमिष्यन्ति। दक्षिण-पश्चिमवर्ति रेल प्रशासनं सर्वाधिकानि 69 रेलयानानि चालयिष्यति। आसनानाम् एकाधिकरणे, अत्यर्थग्रहणे इत्यादिषु चान्यासु कदाचार गतिविधिषु अपि दृष्टिः स्थाप्यते। कठोरतापूर्वकम् ईक्षणा विधीयते। कनाडा रूस देशे 9 प्रतिबन्धान् घोषितवान्। कनाडा रूस देशस्य 14 जनेषु 34 संस्थासु च प्रतिबन्धं करिष्यति, यत्र वैगनर दलेन सम्बद्धानि अपि संघटनानि सन्ति। प्रधानमन्त्री जस्टिन ट्रूडो इत्यसौ टोरंटो इत्यत्र यूक्रेन देशस्य प्रधानमन्त्री डेनिस शिमहल इत्यमुं मिलनान्ते कीव इत्येतस्य नवीन सैन्य समर्थनाय आश्वासनं प्रदत्तवान्। ट्रूडो उक्तवान् यत् कनाडा बेलारूस इत्येतस्य वित्तीय क्षेत्र सम्बद्ध 9 संस्थासु अपि प्रतिबन्धं करोति। 22-उत्तर-2000 कनाडा यूक्रेन देशाय वित्तीय सैन्य मानवीयाम् अन्य सहायतां च प्रादात्। IPL स्पर्धा मालिकायाम् अद्य चेन्नई सुपर किंग्स दलस्य स्पर्धा राजस्थान रॉयल्स दलेन समं भविष्यति। एषा प्रतियोगिता चेन्नई नगरस्य KM चिदम्बरम क्रीडाङ्गणे आयोजयिष्यते। तत्रैव गतदिने क्रीडिते द्वन्द्वे मुम्बई इंडियन्स दलेन स्पर्धा मालिकायाः प्रथमः जयः प्राप्तः। रोमाञ्चककारी द्वन्द्वे दिल्ली कैपिटल्स दलं 6 स्तोभैः पराभूतम् आसीत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।